इतः पूर्वं योगानुशासनं प्रतिज्ञातं तत्र को नाम योगः? योजनं योगः इति तस्यात् योगशब्दार्थः परिज्ञातः। सामान्यतया परिज्ञातस्य वस्तुनः विशेषतया यन्निर्वचनं क्रियते तदेव मन्ये लक्षणस्वरूपम्। लक्षणस्य प्रयोजनं तावत् व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनं योगलक्षणेन योगशास्त्रदर्शित योगपद्धतेः योगत्वं तदितराभ्यः पदार्थेभ्यः तस्य योगस्य भेदस्य परिज्ञायते। अतः इदानीं योगलक्षणं माह सूत्रकारः तस्य लक्षणाभिधित्या इदं सूत्रं प्रवदते। तस्य योगस्य पूर्वोक्त प्रतिज्ञातस्य योगस्य लक्षण कामनया इदं सूत्रं प्रवृत्तं योगः चित्तवृत्ति निरोधः। सर्वशब्दाग्रहणात् संप्रज्ञातोऽपि योगः इत्याख्यायते। यद्यपि चित्तवृत्ति निरोधः यदि योगस्य लक्षणं क्रियते चेत् तर्हि संप्रज्ञात समाधौ चित्तवृत्ति निरोधः सर्वथा न जायते। तत्रेदं लक्षणं किंचन भूतायाः चित्तवृत्तेः तत्र विद्यमानत्वात् चित्तवृत्ति निरोधत्व रूपं लक्षणं तत्र अव्याप्तं स्यात्। भवद्भ्यः विदितमेव यत् लक्षणे त्रयो दोषाः जायन्ते अव्याप्तिः अतिव्याप्तिः असंभवः। यल्लक्षणं समस्तेषु लक्ष्येषु अवर्तमानः सन् किंचिल्लक्ष्ये विद्यमानः अस्ति तत्र अव्याप्ति दोषो भवति। यत्र च यल्लक्षणं समस्तेषु लक्ष्येषु विद्यमानमपि लक्ष्यभिन्नेऽपि गच्छेत् तत् अतिव्याप्तिग्रस्तं भवति। यच्च लक्षणं क्वचिदपि लक्ष्ये न तिष्ठति तत् असंभवग्रस्तम्। चित्तवृत्तिनिरोधः यदि लक्षणं क्रियते समस्तानां चित्तवृत्तीनां निरोधः संप्रज्ञात समाधौ न भवति। काचन चित्तवृत्तिः संप्रज्ञात समाध्यवस्थायामपि विद्यते। अतः चित्तवृत्ति निरोधत्वं योगत्वम् इति लक्षणं संप्रज्ञात समाधौ न गच्छति। अतः लक्षणमिदम् अव्याप्तिग्रस्तम्। इत्याशंकायाः निरासाय सर्वशब्दाग्रहणात् संज्ञातोऽपि योगः इति आख्यायते। एवं भाष्यकाराः प्रतिपादयन्ति। यदि समस्तानां चित्तवृत्तीनां निरोधः योगः एवं लक्षणं क्रियेत चेत् असंप्रज्ञात समाधावेव प्रजिष्यति न तु संप्रज्ञात समाधौ तदा अव्यापि दोषस्य। यदि यत्किंचित् चित्तरूपं यत्किंचित् चित्तवृत्ति निरोधः उच्यते तदा तु संप्रज्ञातेऽपि अस्ति। इदानीम् एतद् विचिन्तनीयमस्ति। यदि सर्वशब्दस्य उपादानं न क्रियते चेत् तर्हि संप्रज्ञात समाधौ अव्याप्तम्। यदि यत्किंचित् चित्तवृत्ति निरोधः क्रियते तो यस्याम् अवस्थायां समाधित्वं नाभ्युपेतम् चित्तावस्थायां मूढावस्थायां विक्षिप्तावस्थायां च तत्रापि काचन चित्तवृत्तीनां निरोधः जायते तर्हि अतिव्याप्तिग्रस्तं भवेत् लक्षणम्। उभयतः पाशारज्जु। यदि सर्वशब्दम् उपादीयते चेत् संप्रज्ञात योगे अव्याप्तिः
यदि सर्वशब्दस्य उपादानं न क्रियते चेत् चित्तमूढविक्षिप्ताद्यवस्थासु अतिव्याप्ति अत्राह। चित्तं हि प्रख्याप्रवृत्तिस्थितिशीलत्वात् त्रिगुण तत्र तेषु कथं न गच्छति उच्यते। प्रख्या ज्ञानं सत्वं सात्विकं ज्ञान रूपम प्रख्या सत्वस्य ज्ञान प्राधान्य अथ च रजस सत्वतमसी स्वयं अक्रिय क्रिया रहित यदा सत्वं रजः प्रवर्तयत् तदा लघु प्रकाशादीनां सर्वत्र प्रकाशः जायते व्यवहरति। यदा रजः तमः प्रवर्तयति तदानीं तामसी वृत्तेः उद्रेकः अभ्युदयः जायते। एषा स्थितिः प्रकृतिस्थ सत्वरजः त्रिगुणात्मिका तत्परिणामभूतं चित्तमपि सत्वरजः त्रिगुणात्मकमेव भवति तदेव प्रदर्शयति। चित्तं हि अप्रख्या प्रवृत्ति स्थितिशीलत्वात् त्रिगुण प्रख्याशीलत्वात् सत्वगुणात्मकं प्रवृत्तिशीलत्वात् रजोगुणात्मकम् अथ च स्थितिशीलत्वात् तमोगुणात्मकम् अनया रीत्या चित्तस्य भवति त्रिगुणात्मकत्वम्। अथ च त्रिगुणात्मिकायाः प्रकृतेः परिणामः अतत्परिणामित्वाच्च चित्ते त्रैगुण्ये कारणं यादृशं तादृगेव कार्यं जायते। यदि चित्तकारणीभूता प्रकृतिः त्रिगुणात्मिका तत्कार्यं चित्तमपि त्रिगुणात्मकमेव। तदेव प्रख्यारूपं हि चित्तसत्त्वं प्रख्यास्वरूपं चित्तसत्त्वं रजस्तमोभ्यां संसृष्टम् ऐश्वर्य विषय प्रियं भवति। चित्तस्य सत्त्वमस्ति अचित्त सत्त्वापेक्षया रजस्तमसोः न्यूनत्वम् ऊने रजस्तमसि विद्येते। एतादृश अवस्थत्वस्य प्राधान्यमस्ति रजस्तमसोश्च गौणत्वमेव विद्यते यतो हि ऊर्णत्वात्। तदानीम् ऐश्वर्य विषय प्रियं भवति पुरुषः। पुरुषः हि तदर्थं प्रियं भवति पुरुषस्य यतो हि प्रकृतितः संयुक्तः विद्यते। प्रकृतेः यादृशाः गुणाः जायन्ते तत्सान्निध्यात् तेषामेव गुणानां पुरुषेऽपि प्रतीतिर्जायते। अतः यदा सत्वस्य प्राधान्यं रजस्तमसोश्च अप्राधान्यम् एतादृश दशायाम् ऐश्वर्य अणिमादि ऐश्वर्यं शब्दस्पर्श रूप रसादि विषय प्रियं भवति पुरुषस्य। तदेव चित्तसत्त्वं तमसानुविद्धं रजसः तमोपेक्षया न्यूनताभ्यासं तामसी वृत्तेः उद्रेकः जातः अस्यां दशायां अधर्म अज्ञान अवैराग्य अनैश्वर्य उपगम उन्मुखं भवति। एतदर्थं अधार्मिकः भवति अज्ञानी अवैराग्यशीलः ऐश्वर्यरहितः जायते। तदेवं प्रक्षीणमोहाभरणं सर्वतः प्रद्योतमानम् अनुविद्यं रजो मात्रया धर्म ज्ञान वैराग्यैः क्षिप्तावस्था मूढ़ावस्था अथ च विक्षिप्तावस्था। प्रथमं यदुक्तं सत्त्वस्य प्राधान्यम् अथ च रजस्तमसोः साम्यं। यादृशी स्थितिः राजसी वृत्तेः तादृशेव स्थितिः तामसी वृत्तेः।
एतादृशावस्था क्षिप्तावस्था जायते। क्षिप्तावस्थायां पुरुषस्य चित्तस्य वा ऐश्वर्यम् अनिनादिकम् अथ च विषयः शब्द स्पर्शब्द रूप रसादयः प्रिया भवन्ति। तत्प्रियः स भवति। यदेव चित्तसत्त्वं तमसानुविद्धम् अधर्माज्ञात अथ च मूढ़ावस्था। मूढ़ावस्था निद्रावृत्तिवत् किमपि न करोति मूढ़ः यथा निद्रितः सन् निद्रावस्थायां किमपि विवेकात्मकम् अविवेकात्मकं वा किमपि कार्यं न सम्पादयति तथैव मूढ़ावस्थायां अधर्मेण अज्ञानेन अवैराग्येण अनैश्वर्येण च उपेतः भवति। तदेव चित्तसत्त्वं त्रिषु अवस्थासु विद्यते। प्रक्षीणमोहावरणम्। प्रक्षीणः मोहस्य आवरणानि यस्याम् अवस्थायां तत् प्रक्षीणमोहावरणम्। मोहस्य तेन सुख दुःख मोहात्मकस्य यदा प्रक्षयो जातः विक्षिप्तावस्था प्रक्षयो जातः तत् तदानीं किंचित् मात्रं निरोधोऽपि भवति। सर्वतः सद्योतमानं सत्त्वप्राधान्यात् और तमसः तामसी वृत्ति तु तत्र लुप्तप्राय। राजसी वृत्तिरस्ति यतः रजो गुण एव प्रवर्तको भवति। सत्त्वतमसी तु स्वयमक्रिये तत्प्रवर्तकस्य रजस्य विद्यमानत्वेपि तामसी वृत्तेः अभावात् तद्गुणानां सुखदुःखमोहात्मकानां यस्याम् अवस्थायां क्षयो जातः। अतः प्रक्षीणमोहावरणं सर्वतः विद्योतमानं प्रकाशमानं परितः रजो मात्रया धर्म ज्ञान वैराग्यैश्वर्यो पदं भवति। रजसा धिष्ठितं तमः सत्त्वम् तमसश्च विलीनप्रायता ईदृशी दशा विक्षिप्तावस्था तस्याम् अवस्थायां धर्म ज्ञान वैराग्य ऐश्वर्यो पदं भवति। ऐश्वर्यो उन्मुखं भवति। तत्रैव सन्नद्धो भवति संश्लिष्यते। अतः ये आसु त्रिषु अवस्थासु वृत्तयः विद्यन्ते। तत्र ऐश्वर्य विषयिणी वा भवेत्। अत्र द्वितीयावस्थायाम् अधर्माज्ञान विषय विचारकारा अन्ते च धर्म ज्ञान वैराग्याकारा वृत्तयः प्रचलन्ति। अतः तत्प्रचित्त वृत्ति विनिरोधो नास्ति। अतः चित्तावस्थायामपि इदं लक्षणं न गच्छति। एतादृशीदृश्यः वृत्तयः चित्तावस्थायां मूढ़ावस्थायां अथ च विक्षिप्तावस्थायां सन्ति। अतः तेषु तेषु अव्याप्तिर्न भवति। सर्वपदानुपादानि पूर्वं कीदृशी शंका आसीत्। यदि सर्वपदं दीयते चेत् संप्रज्ञात समाधौ अव्याप्तिः। यदि सर्वपदं न दीयते चेत् कस्याञ्चित् चित्तवृत्तेः निरोधः एतादृश अवस्थास्वपि विद्यते तत्र योगत्वं नाभ्युपेयते। अतः एतासु अवस्थासु अतिव्याप्ति चित्तावस्थायां मूढ़ावस्थायां तत्रापि परस्परापेक्षा में पूर्वदिन उक्तं तदपेक्षया तस्य वृत्तयः ह्रसमाणाः सन्ति। अपरवृत्तेः ह्रासः विनाशः जायते। अनया रीत्या वृत्तीनां निरोधस्तु तत्तेषु तेषु तेष्वपि विद्यते। अतः तत्र लक्षणस्य अतिव्याप्ति समाधित्वं च
चित्तावस्थायां मूढ़ावस्थायां विक्षिप्तावस्थायां नाभिपेयते। तो अलक्ष्य भूतासु एतासु त्रिविधावस्थासु समाधियोग चित्तवृत्ति निरोध रूप लक्षण से अतिव्याप्ति। अलक्ष्ये लक्षण तत्व अतिव्याप्ति। अतः भाष्यकारा तिष्वपि अवस्थासु एवं विधा वृत्तयः विद्यन्ते। एतादृश्यः वृत्तयः प्रचलमानाः विद्यमानाः सन्ति। अतः वृत्ति निरोधत्वं तत्र नास्ति। सर्वपदानुपादानेपि ये आसु अवस्थासु नापि व्याप्ति इत्येवं तदेव इदानीं द्विविधावस्थासु समाधित्वं योगत्वं स्वीक्रियते। एकाग्रतावस्था अथ च निरोधावस्था। तो जल लक्षण तत्र समन्वय, यत् अलक्षण तत्र वारणं कृतमस्ति। तो वारणं तु इदानीं कृतं, लेकिन द्विविधासु अवस्थासु एकाग्रावस्था अथ च निरोधावस्था तयोः लक्षण समन्वय क्रियते। तत्र सार्वभौम सर्वास्वपि भूमिषु चित्तवृत्तीनां निरोधः जायते। परन्तु तत्र उक्तमासीत् अग्रे प्रतिपादयिष्यन्ति क्लेशादि परिपन्थितवे सत् वृत्ति चित्तवृत्ति निरोध। यदि चित्तवृत्ति निरोध स्वरूप तदा सार्वभौम चित्तस्य धर्मो भवति। परंतु तदेव योग चित्तवृत्ति निरोधी लक्षणेनापि मूले समागच्छति। भवति चित्तवृत्ति निरोधत्वं चित्तवृत्ति निरोधितया समस्तानां भूमीनां धर्मत्वं सार्वभौमश्चित्तस्य धर्म स्थापयितुं शक्यते वृत्ति निरोधरूपा। परंतु क्लेश कर्म आसक्ति परिपंथितवे सत् विरोधितवे सत् एतादृश इममेव आशयं गृहीत्वा भाष्यकारः एवं समन्वयः करोति। क्लेश कर्म आशय परिपंथितवे सत् चित्तवृत्ति निरोधत्व। इदानीं त्रिष्वपि अवस्थासु क्लेश कर्मादीनां सत्वं प्रतिपादितं। तत्र यो हि निरोधः तत्र अर्थात त्रिषु अवस्थासु यो हि निरोधः क्लेश कर्म आशय परिपंथी न भवति। निरोधस्तु भवति सार्वभौमश्चित्तस्य धर्म नास्ति संदेह। चित्तावस्थायां मूढ़ावस्थायां विक्षिप्तावस्थायां परंतु सः निरोध योग पदवाच्यो न भवति अपितु विशिष्टस्य निरोधस्य योग पदवाच्यता। वैशिष्ट्यञ्च किं चिन्तावद् विशेषान् क्लेश कर्म आशय परिपंथी विरोधित्व विशिष्ट वृत्ति निरोधित। यतो हि क्लेश कर्मादयः आसु त्रिविधासु अवस्थासु विद्यन्ते। अतः तासु अवस्थासु विद्यमानस्य निरोधस्य क्लेश कर्म आशय परिपंथित्वं नास्ति। तो विशेष्यस्य विद्यमानत्वेति विशेषणस्य क्लेश कर्मादि परिपंथित्वस्य अभावात् विशेषणाभाव प्रयुक्तः विशिष्टाभावः तत्र विशिष्टाभाव एव अत्र योगस्य लक्षणं न केवलं विशेष्याभाव इत्येवं भाष्यकारः टीकाकर्तृभिः प्रतिपादितम्। तदे रजो लेशमलापेतं स्वरूप प्रतिष्ठत्। इदानीं चतुर्थी या अवस्था एकाग्रता विद्यते तत्र तस्याम् अवस्थां तदेव चित्तसत्त्वं
सर्वत्र तदेव पदेन चित्त सत्वमेव गृहीतम रजो लेशमलापेतम रजसः लेशमात्रमपि संसर्गः न मतलब स्वरूप प्रतिष्ठम पुरुषः स्वस्वरूपे प्रतिष्ठिता प्रतिष्ठम सप्तपुरुषान्यता ख्याति मात्रम धर्म में ध्यानोपदम भवति तच्च संप्रज्ञातावस्थैव एकाग्रता भवति तत्र पुरुषस्य स्वरूप प्रतिष्ठानुकूलम इत्यस्य अर्थः सप्तपुरुषान्यता ख्याति मात्रम प्रकृति पुरुषयोः सत्वं प्रकृति पुरुषश्चेतनः तयोः यत् अन्यथा ख्याति विवेक ज्ञान ख्याति मात्रम धर्म मेघ ध्यानोपगम धर्म मेघोन्मुख धर्म मेघ समाधि तत्र भवति संपन्नोऽपि सन् सर्व समस्तानां बाह्याभ्यंतर वृत्तीनां यत्र प्रतिरोधः जातः तदानु अणिमादि ऐश्वर्यं लब्धुं पुरुषः समर्थ चित्तस्यापि सामर्थ्यं परंतु तन्मुखं न भवति तदेव सूत्रे एवं वदिष्यन्ति अकुसीदस्य दृष्टान्तः प्रदत्तः प्याजभक्षकः रूप्यकाणां वितरणेऽपि यदि कश्चन ब्याजं न वाञ्छति संपन्नोऽपि रूप्यकादि संपन्न अधिकारोऽपि विद्यते परंतु तद्ग्रहणार्थं तस्य प्रवृत्तिर्न भवेत् यथा तथैव सर्वविधान सत्वरजस्तमो गुण जन्यानां वृत्तीनां निरोधे जातेऽपि किंचित् ऐश्वर्यादि विषयं दैविकं दैहिकं वा सुखं यत्र न कामयते यस्यां समाधिः सर्वथा परितृप्तः संतुष्टः कस्यापि भोगस्य स्वर्गस्य वा सांसारिक सुखस्य वा दृष्टस्य वा आनुश्रविकस्य वा सर्वेषु विषयेषु भोग विषये तृष्णा यत्र न जायते एवं भूतः यः समाधि समाधि धर्म मेघ समाधि यथा सेचनम में सेचन धातु उच्यते तो मेघ यथा जलां जलवर्षणादौ समर्था तथैव अस्याम अवस्थायां ज्ञानस्य उत्पत्तिर्भवति अतः धर्म मेघोन्मुख धर्म मेघ ध्यानोपगम भवति अतः निर्बीज समाधि साक्षात अंगभूत संप्रज्ञात योगा भवति सैव एकाग्रता पदवाच्य तत्परम तत्संख्यानम इत्याचक्षते तदनंतरम या निरोधात्मके अवस्था विद्यते तत् असंप्रज्ञात समाधिना आचक्षते इदानीं असंप्रज्ञात समाध्यवस्थायां सांख्यमते तु यथा प्रतिपादितमस्ति विवेक ख्याति यथा विवेक ज्ञाने जाते मोक्ष संजायते परंतु अत्र विवेक ख्यातेरपि परित्यागः कृतमस्ति असंप्रज्ञात समाध्यवस्थायां विवेक ख्यातेरपि तिरोभावः संजायते तदेव वदति कथं भो आख्यास ख्यातिमपि त्यजति तर्हि किं भविष्यति असंप्रज्ञातावस्थायां तदेव विचार चिति शक्ति एकम एकाख्याति अपरा चिति शक्ति तो चिति शक्ति विपरीताख्याति वही अन्यथा ख्याति वो जो इनका है विवेक ज्ञान सप्त पुरुषान्यता
अन्यथा के अन्यथा, अन्यथा भिन्नत्व है ना। तो अन्यता ख्याति तावत स्थिति शक्ति अपेक्षाया अन्यता, अन्यस्य भाव, अन्यता, अन्यत्वम भिन्नत्वम भेद विवेक। जबकि तो चित्त शक्ति परिणाम, चित्त शक्ति परिमाण परिणाम प्रतिसंक्रमा दर्शित विषय अनंता च चित्त शक्ति स्वरूपम ईदृशम चित्त शक्ति परिणामो न भव यद्यत एतन मते यत यत परिणामी भवति तत्तत् अनित्यं भव। परिणामी यदि भवति चित्तस्य परिणाम चित्तः परिणति विशेषः तस्यापि परिणामः अतः अनित्यम्। तो चित्त शक्ति पुरुष सच अपरिणामी अथ च क्रियारहित अथ च दर्शित विषय। दर्शित विषय कहा पुरुष कथम, तो पुरुषे था चित्ते विद्यमान चित्ते गृहीता विषय चित्त पुरुषयो अविवेक ग्रह चित्तगता अनुभूता अनुभूत चित्त विद्यमान चित्ते नैव अनुभूता विषय चित्ताकारतया भासमान पुरुष स्वस्मिन् अभ्युपगच्छति। तो भी दर्शित विषय संज्ञा। अथ च सुख दुख मोहात्मका परिणामा परिणामिषु चित्तादिस्येव भवति। परिणति विषय से अव्यक्तादि व्यक्तादि रूपे महदादौ एव भवितुम् पुरुषे न। अतः सुख दुखादि दोषरहिता चित्त शक्ति अथ च अनंता तस्य विनाशोऽपि न भवति। नोत्पद्यते न वा परिणमते न वा विवर्तते। अतः अनंता इयं चित्त शक्ति। चित्त शक्ति ईदृशं स्वरूप और इयं विवेक ख्याति ज्ञाति ज्ञानम ज्ञानं च चित्तस्य धर्म अध्यवसायो बुद्धिरेव चित्तम् अध्यवसायो बुद्धि तस्यैव धर्म ज्ञानम विराग ऐश्वर्यम सात्विकम तामसम वा अधर्माज्ञान अवैराग्यन ऐश्वर्यादिकम सर्व। अतः सत्वगुणात्मिका चय्यम अतः विपरीता विवेक ख्याति चित्त शक्तिता विपरीता विद्यते। अतः तस्यां विरक्तं चित्तं तामपि ख्यातिं निरुणति। अतः तस्यां विरक्तं अनित्यभूता परिणामिनी अशुद्धा च शांता च स्वकारणे विलीना च भवत्यैव शांतत्वम् तामपि असंप्रज्ञातावस्थायां निरोधः जायते। साथी सुनो तदवस्थं संस्कारोपगम भवति यस्याम अवस्थायां ख्यातेः अभ्युदयः जायते तदानीं संस्कारोन्मुखं भवति। संप्रज्ञातावस्था संस्कारोन्मुखं भवति। सः निर्बीज समाधि न तत्र किंचित्। संस्कारोपगम तो सारा संप्रज्ञात के साथ में संस्कारो भवति संस्कारस्यापि नाशः तत्र जायते। संस्कार फलोन्मुख संस्कार अपने परंतु संस्कारों की
स्वसहकारी सहकारेण किंचित उत्पादयितुं क्षमा भविष्य। यदा कश्चन तस्य सहकारी सत्वरजस्तमो गुणादिकं तत्र नास्ति तो तस्य निर्बीजत्वा अतएव निर्बीज समाधि एकम कार ईश्वरा जता समस्त से जगत न्याय मते कार परंतु प्रलयावस्थायां किमपि नोत्पादयति। यदा सहकारी संसर्गस्य चित्तं न तिष्ठति परंतु प्रकृति सुतिष्ठत्येव न सत्तेपि किमपि नोत्पद्यते। कोऽपि केऽपि गुणदोषादयः पुरुषेण जायन्ते प्रकृतेर्विनाशस्तु न भवति। न वा प्रकृतेः कस्मिंश्चित् अन्यस्मिन् द्रव्ये तिरोधानमपि न भवति। प्रकृतिस्तिष्ठति प्रकृतिर्नित्या विद्यते पुरुषस्य नित्यः तथापि संसारः तस्य पुरुषस्य कृते यो हि मुक्तः संजाता संसारो न भवति न वा गुणदोषादयः जायन्ते। तदानीं संस्कारो पदं भवति अर्थात् संस्कार शेषः जायते। संस्कार शेषः ते जायते वाक्येपि व्याख्यानं भविष्यत्येव। तदवस्थं संस्कारोपवने सः निर्बीज समाधि न तत्र किंचित संप्रज्ञायते बोध्यते किमपि न इति असंप्रज्ञाता द्विविध संयोगश्चित्तवृत्ति निरोधः इति सहयोगः द्विविध चित्त। द्वितीयं सूत्रम् अवतारय तस्येति पूर्व सूत्रोपात्तं द्विविधं योगं परामर्शत्। पूर्व सूत्रे समागतं द्विविधं संप्रज्ञाता संप्रज्ञात भेदेन द्विविधं योग लक्ष्य योग चित्तवृत्ति निरूप्यन्ते यस्मिन् प्रमाणादिवृत्तयः अवस्था विशेषे चित्तस्य सः अवस्था विशेषो योगः निरुध्यन्ते अवरुध्यन्ते वृत्तयः प्रमाण विपर्यय विकल्प निद्रा एतादृशी पंचविधानां वृत्तीनां यस्याम् अवस्थायाम् अवस्था विशेषे एकाग्रतायां वा भवेत् निरोधावस्थायां भवेत् स्पष्टीकृतमस्ति। चित्तस्य सः अवस्था विशेषो योगः एकाग्रावस्था अथ च निरोधावस्थे च योगः। ननु संप्रज्ञातस्य योगस्य अव्यापकत्वात् अव्यापि दोषः जद्दत्तः तत्रापि चित्तवृत्ति निरोध संप्रज्ञातस्य योगस्य अव्यापक लक्षणं न गतं तत्र वृत्तयस्तिष्ठन्ति ध्येयाकारा वृत्ति यदा पूर्वनिरुक्ता सा तु वृत्ति अस्ति तस्याः वृत्ते निरोधस्तु न संजातः अदम इदं लक्षणम् अव्याप्तम्। अनिरुद्धा हि तत्र सा उच्यते एव स्पष्टं करोति का वृत्तिः विद्यते राजसी राजस्याः वृत्ते कामस्याः वृत्ते निरोधः एकाग्रावस्थायां जायते परंतु सात्विकी या वृत्ति सात वृत्ति तत्र तिष्ठति। अच्छा यदि सर्वचित्ता अनिरुद्धा तत्र सात्विकी चित्तवृत्ति इत्यतः सर्वशब्दः इदानीं लक्षणे प्रविष्टो नास्ति चित्तवृत्ति निरोधः। तो चित्तवृत्तीनां निरोधस्तु राजसी तामसी वृत्ति निरुद्धा अस्ति अतः चित्तवृत्ति निरोधत्वं तस्यामपि संप्रज्ञातावस्थायामपि अस्त्येव अतः संप्रज्ञात योगे नाप्यति। सर्वशब्दाः यदि सर्वचित्तवृत्ति निरोध इत्युच्येत भवेत् अज्ञात संप्रज्ञातस्य संप्रज्ञाते न गच्छेत् भवतु नाम क्लेश कर्म विपाकाशय परिपंथा चित्तवृत्ति निरोधस्तु तमपि संग्रहणाति अत्रैवोक्तम्। क्लेश कर्म विपाकाशय परिपंथा माने विरोधी प्रतिबंधी का चित्तवृत्ति निरोध परिपंथा प्रथम चित्तवृत्ति निरोध तत्रापि विद्यते अर्थात लक्षण स्वरूपम ज्ञातव्यम क्लेश कर्म विपाकाशय परिपंथित्व विशिष्ट चित्तवृत्ति निरोधत्व
समाधि संयोग से रक्षति। तो तत्र के लिए सात्विकी वृत्ति विद्यते। सात्विकी या वृत्ति विद्यते सातु न क्लेश कर्म विपाकाशयस्य विरोधिनी विद्यते। सात्विकी वृत्ति राजस वृत्तिया तामस वृत्तिया क्लेशादीनाम अभ्युदय उद्रेक। सात्विक वृत्तिया तेषां उद्रेको न भवति। देवानां सप्त प्रधाना देवा रज प्रधानाः मानवाः देवाः स्वर्गे तिष्ठन्ति। स्वर्गस्य यन्न दुःखेन संभिन्नं न च घरस्समनन्तरम् अभिलाषोपनीतं च तत्सुखं स्वसदा। अतः सात्विकी यदि वृत्तिः तत्र विद्यमाना विद्यते पूर्वोक्तं मिश्रेण सात्विकी वृत्तिः तत्र तिष्ठति। राजस वृत्तीनां निरोधः तत्र जायते। अनेन सूचितं भवति राजसी या वृत्ति तामसी या वृत्ति सा क्लेश कर्म विपाकाशयस्य मूलभूता कारणीभूता। सात्विकी वृत्ति न परिपंथी क्लेश कर्म विपाकाशय परिपंथित्व विशिष्ट चित्त वृत्ति निरोधत्व तामपि संग्रहण। अच्छा तामपि अवस्था तमपि है संप्रज्ञात ग्रहणात् संप्रज्ञात से बहुत न संदेह कथन स्थिति तो ये में तमपि संग्रहण तत्रापि राजस तामस चित्त वृत्ति निरोधात् स्पष्टम निरोधात् तस्य च तद्भावात् तत्सत्वा राजस तामस वृत्ति निरोधा संप्रज्ञातावस्थायां विद्यते। राजस तामस वृत्तयश्च राजस तामस वृत्तीनां तत्र सत्त्वा तद्भाव कुतः पुनः एकस्य चित्तस्य ये अन्यत् उच्यते। तत्रापि राजस तामस चित्त वृत्ति निरोधात् तस्य सत्त्वा पुनः पुनः एकस्य चित्तस्य चित्ते एकं वस्तु केनापि एकेन अपरेण वस्तुना संबंधः एकस्य वस्तुना संभवति। एक घट एक पट तो पट एकेन घटेनैव संबद्धः भवितुम्। जगति विद्यमानैः समस्तैः घटैः साकम् एकस्य पटस्य सम्बन्धः कथं भवितुमर्हति। तर्हि चित्तम् एकम् एकं चित्तं भिन्न भिन्न अवस्थासु संबद्धं कथं स्यात्। चित्तस्य एकत्वात् अवस्थायाश्च नानात्वात् एकस्य चित्तस्य क्षिप्तावस्थया मूढ़ावस्थया विक्षिप्तावस्थया एकाग्रतावस्थया अथ किम संप्रज्ञात तदेव चित्तं रजोलेशमलापीतं भवति। समस्त एवं रीत्या बह्व्यः अवस्थाः सन्ति तासु सर्वासु अवस्थासु एकेन चित्तेन साकं समस्तानां संबंधः कथं भवति। ये स प्रश्नः उदेति। कुतः पुनः एकस्य चित्तस्य क्षिप्तादि भूमिभिः सम्बन्धः। अब किमर्थं सम्बन्धः सम्बन्धः भवतु न तस्य सम्बन्धस्य प्रयोजनं किम्। प्रयोजनमनुद्दिश्य मन्दोऽपि न प्रवर्तते इति सिद्धान्तः। तर्हि तादृश सम्बन्धस्य किमर्थं च किमर्थं च एवमवस्थस्य चित्तस्य वृत्तयोः प्रयोजनं किम्। कस्मै प्रयोजनाय एतेषां निरोधः करणीयः। निरोधस्य च वृत्ति एतैः साकं चित्तस्य यो हि सम्बन्धः तस्य सम्बन्धस्य सम्बन्ध प्रतियोगिनः एकत्वात्
संबंधानुयोगिनश्च अनेकत्वा। तो एक प्रतियोगी अधेयभूत प्रतियोगी अनेकेभ्य अनियोगिभ्य साकं कथम संपद्येते का प्रश्न। अथ च वृत्तीनां निरोध दीर्घकाल नयंतरीय सत्कारात् सेवितार्थ ईश्वर कृपया वा भवतु येन केनापि भवतु परंतु तस्य प्रयोजनं किमर्थम वृत्तयः निरोधव्याः अस्याः परिस्थितौ वाः कुतः पुनरेकस्य चित्तस्य चित्तादिभूमि सम्बन्धः किमर्थं च एवम् अवस्थस्य चित्तस्य वृत्तयो निरोधव्याः इत्याशंक्य प्रथमम् अवस्था संबंध हेतु कस्मात् कारणात् एकस्यैव चित्तस्य किं साधन केन हेतुना भिन्नाभि अवस्थाभि साकं पुरुषस्य सम्बन्धः तत्र प्रथम आकांक्षायाः उपशमार्थमाह चित्तम हि मूल चित्तम ही प्रख्याति चित्तम ही त्रिगुणात्मक प्रख्या प्रवृत्ति स्थितिशीलता चित्तम तावत् एकम परंतु स्वभाव त्रिविध सत्वगुणात्मक रजोगुणात्मक तमोगुण चित्त सत्व यद विद्यते तत् प्रख्या सत्वगुण प्रधान रजस प्रवर्तकत्वात् प्रवृत्ति स्वभावता रजसा तमसा स्थिरत्वात् निद्रावत् निद्रावृत्त समत्वात् तत्र स्थितिर्जायते किमपि न करोति अहम तो न तत्र गच्छामि अहम भोजनमपि न करिष्यामि इदानीं स्वापनमेव भविष्यति एतादृशः अकर्मण्यः यदा संजायते शैवावस्था मूढ़ावस्था सा तामसी वृत्ति तो रजस तमस त्रिगुणात्मकं व्यतः विचारणीयं किमत्र अस्ति चित्तम एकम अनेकाधि अवस्थाधि साकं कथम तस्य संबंधः अतः चित्तस्य एकत्वेति तस्य त्रैविध्यम उत्पादयति त्रिविधम संजातम यतो हि प्रख्याशीलत्वात् सत्वगुणम प्रख्या ज्ञान शब्द से पर्याय ज्ञानशीलत्वात् ज्ञान स्वभावत्वात् सप्तम लघु प्रकाशक मिथ्यम उपस्तंभकम चलन चरज गुरुवर्णकमेव तमा प्रदीपवत् चारसतो वर्ते ये था सांख्य शास्त्रे सर्वेषां स्वभाव प्रतिपादिता तथैव स्वभावता अत्र एवं तो ना न विद्या अविद्या यदि विस्पत्ति स्वीक्रियते तदा तु विद्याया अभाव विपर्ययो अभाव है ना अभावता स्वीकृत परंतु अविद्या वृत्ति पृथक प्रतिपादित हाँ पृथक अविद्या स्मिता राग द्वेषाभिनिवेशा पंचक्लेशेषु परिगणिता अविद्या विद्य से अत्र वृत्तया पंचत्रय्या प्रमाण विपर्यय विकल्प निद्रा स्मृतयः एवं रूपेण विपर्ययस्य मिथ्या ज्ञान स्वरूपस्य विपर्ययो मिथ्या ज्ञानम असद रूप प्रतिष्ठम जत्र मिथ्या ज्ञानादेः
वर्णनमस्ति तत्र मिथ्या ज्ञानस्य गुणरूपता भवति। अविद्या तावत् तत्र द्रव्यभूता विद्यते, द्रव्यात्मिका विद्यते। अविद्या विपर्ययोः मिथ्या ज्ञानस्य भेदा विद्यते। तत्र वृत्ति मध्ये समा सूत्रकारेण स्पष्टं वदति। तत्र वृत्तयः अविद्या च क्लेशाः पंचक्लेशो च विद्यते। तस्य ज्ञानाभाव रूपता प्रतिपादेयं सुन्नाम पंच विपर्ययस्य कथन विपर्यय अभाव भिन्न अभावस्य ग्रहणं भवति न। ज्ञानस्य तु विपरीत ज्ञानम्, विपरीत ज्ञानम् विपर्यय कथम एकमिति। अविद्या विपर्ययो अविद्या का देखो रविशंकर क्या हम तो कभी देखे नहीं, लेकिन कम से कम जैनियों का युगियों का चारू खर्च देखे हिंदी एक कभी पढ़ दिया देखा हम दो चार तो जितनी है सब मनमानी करते हैं। वो पंक्ति कुछ कह रही है, भाव कुछ कर रहा है। अभी तक भाष्यकार और व्याख्याकारों में से ये भाष्यकार और व्याख्याकार और किसी ने ये जो छपा हुई मूवी पुस्तक है जो कि बिल्कुल वाचस्पति मिश्र से भिन्न लगता है, बिल्कुल भिन्न लगे आप बता। और ये भास्वती का पातंजल और रहस्य का, इनको तो मालूम पड़ रहा है कि भाष्य से कोई संबंध है नहीं, मतलब का छपा हुआ एक ही प्रामाणिकता इसमें हमको लगी। इसके पहले तो न पढ़ा कोई संबंध है इससे हमें नहीं था, लेकिन अनुभव किया कि वाचस्पति मिश्र ने जो व्याख्या की वो कुछ संगत प्रतीत होती, कुछ का संगत 16 आना सिद्धांत से उससे बढ़ करके कुछ कहना भी हम लोगों के लिए यहाँ अपचार ही है। बाकी को तो इनसे मिलना जुलना तो होगा। किसी काव्य का श्लोक लिखोगे, कोई ये करोगे, और अधिकतर बाधाओं ने लिखा हो जैन मुनि कौन ये लोगों का शुरू किए जो आया तो लिखा है। हिंदी कोई भी प्रामाणिकता को प्राप्त नहीं है ना, तो ओकरे चक्कर मत करो। शब्दार्थ आप लोग विद्वान, अविद्या पदार्थ विपर्य पदार्थ को सोचने को यदि वह विद्या माने ज्ञान और अविद्या माने ज्ञानाभाव, तो ज्ञान और ज्ञानाभाव अर्थ करना तो भी ज्ञान पदार्थ भिन्न होगा, ज्ञान पदार्थ अभाव रूप पड़ेगा विद्या। यदि मिथ्या ज्ञानम विपर्य है तो एक है अभाव रूप और ये मिथ्या प्रतीति है कि दोनों की एक रूपता कथमत शास्त्रकारों से संभव नहीं है। तो अगर ये दोनों तक व्याकरण दृष्टया या साहित्य दृष्टया किसी शास्त्र दृष्टया एकाकारता को प्राप्त करते तब हम विचार भी सकते थे कि ये रूप है कि नहीं। अगर इस स्पष्ट भाष्य में अलग अलग उल्लेख है क्लेशत्व है ना, इसलिए ये नहीं है। क्लेश एक तरह से हुआ फल, और ये जो वृत्तियां भाई क्लेश कारणी इनके द्वारा क्लेश की अनुभूति होती है। चलो व्यक्ति बढ़ो। हाँ हाँ ठीक है ना, अनेकावस्था हो गया क्या के रूप हाँ। तो ये कहा चित्तम प्रख्या, ये स्वभाव प्रयात्मक सत्व रजस तमस त्रिगुणात्मकम चित्तम भवति मूले विद्यते प्रख्या प्रवृत्ति स्थितिशीलत्वात् त्रिगुण तस्य व्याख्यानम तत्व विशारद्यान क्रियते।
प्रख्याशीलत्वात् सत्वगुणं भवति, प्रवृत्तिशीलत्वात् रजोगुण, स्थितिशीलत्वात् तमोगुण। सुस्पष्टमेतम्। प्रख्याग्रहणम् उपलक्षणम्। अत्र उक्तं प्रख्याशीलत्वात्। प्रख्यापदेन सत्वस्य अनेके परिणाम अन्येपि ग्राह्या। उपलक्षणं यत् अत्र न प्रदर्शितम् अन्यतोऽपि तद् अन्यस्यापि बोधकम्। उक्तं न्यूनम् अधिकस्य संग्राहकम्। उपलक्षणं कस्य संग्राहकम्? तो वही कह रहे हैं कि तेन अन्येपि सात्विकाः प्रसाद लाघव प्रीत्यादयः स्वभावः संग्राह्य चित्तस्य। चित्तस्य केवलं न सात्विक स्वभावः प्रत्यैव नास्ति, प्रख्यातिरिक्तमपि प्रसाद लाघव प्रत्यादयः बोधिता भवन्। प्रवृत्त्या च द्वितीयस्य रजोधिकार भूतायाः प्रवृत्ते। प्रवृत्त्या अत्र परितापशोकादयः राजसा स्वभावः अपि द्रव्या। प्रवृत्ति विरोधी तमोवृत्ति धर्म स्थिति प्रवर्तते और स्थिति तद विपरीता पदमपि न गच्छति सैव स्थिति। तर्हि वही प्रवृत्ति विरोधी तमोवृत्ति धर्म स्थिति स्थित्यापि गौरवा वर्ण दैन्यादय उपलक्ष्यन्ते। विषाद दीनता और प्रीति विषादात्मका सप्तम लघु गुण प्रकाश गुरु वर्ण समेव तम। तो तामसी वृत्ति गौरवम आवरणम अथ च विषाद सावत्र उक्तमस्ति। परिताप प्रवृत्ति विरोधी तमोगुण स्थिति ग्रहण। स्थिति शब्देन तामस स्वभावस्य ग्रहणं कृतमस्ति। तत्र तदपि उपलक्षणं गौरवस्य आवरणस्य दैन्यस्य च उपलक्षकम्। एक स्वभावः तामसा भवति। एतदुक्तं भवति एकमपि चित्तं त्रिगुण निर्मिततया गुणानां च वैषम्येन परस्पर विमर्श वैचित्र्या विचित्र परिमाणः सत् अनेकावस्थाम् उपपद्यते। चित्तस्यापि अनेका अवस्था परस्परम अभिभावा न भवा। एकम सत्वम अभिभूतम रजः उद्भूतम भिन्नावस्था जाता। रजस्य अभिभवः सत्वस्य च उद्भवः अनभिभवः तत्र एकावस्था भिन्न। तो गुणानां परिणामादपि भिन्नत्वम् अतेषाम् उपमर्दादपि विमर्दादपि तत्र वैचित्र्यं भवति। विचित्र परिणामवतः चित्तस्य भवति अनेकावस्था। तो चित्तेऽपि अनेकत्वम् अवस्थास्वपि अनेकत्वम्। तत्र एकैकेन साकम् एकैकस्य सम्बन्ध प्रतिपादने न कापि क्षति। चित्ताध्या एव चित्तस्य भूमि यथा संभवम् अवान्तरावस्था भेदवती आदर्शयति प्रत्यारूपमे। चित्ताध्याये चित्तस्य भूमि चित्तस्य भूमयः चित्ताध्याः वै चित्तं मूढ़ं विक्षिप्तं पंचविधा भूमि यथा संभव अवान्तरावस्था भेदवती। यथा संभव मध्ये मध्ये भिन्ना भिन्नावस्था वती जायते। अतः तदेव उक्तं प्रख्यारूपं हि चित्तरूपेण परिणतं सत्वं चित्तसत्वं। तदेव प्रख्यारूपतया तत्व प्राधान्यं चित्तस्य यतो हि चित्तं सत्वगुण प्रधानम् अतः प्रख्यारूपम्। प्रख्यारूपं हि चित्तं सत्व प्रधानं भवति। अत्र सत्वस्य प्राधान्यं यत्र चित्तं सत्वात् किंचित ऊर्ध्वे न्यूने स्वल्पे रजस्तमसि यदा अन्यथा समय सत्वापेक्षया रजस्तमसो न्यूनत्वं स्वल्पत्वं ऊर्ध्वम्।
परंतु तयोः परस्परं समत्वमस्ति समे च भवता तदा ऐश्वर्यं च विषयाश्च शब्दादयः तान्येव प्रियाणि भवन्तु तस्य प्रियाणि यस्य तत्तत् ऐश्वर्य विषय प्रियं भवति मूले अस्ति ऐश्वर्याणि अणिमादि ऐश्वर्य वैभवान् अथ च शब्दस्पर्शरूप रसगन्धादयः तस्य चित्तस्य प्रिया भवति तत्रैव प्रवर्तते कदा प्रवर्तते यदा रजस्तमसो साम्यावस्था अथ च सत्वात् रजस्तमसो किंचित् न्यूनत्वं तदा ऐश्वर्यं कामयते विषयाणां च कामना जायते एतादृशावस्था एकावस्था संजाता ईदृशी रजस्तमसो साम्य साम्यम रजस्तमसो साम्य सत्वात् स्वल्पत्वम् अपराधोच्यते जतुक्तमासीत् परस्पर विमर्द वैचित्र्या विचित्र परिणामा भवन्ति उक्तमासीत् पूर्वं तदेव स्मृति। अच्छा तत्र चित्तम सत्वात् किंचित ऊन हो गए तो ऐश्वर्यम शब्दाभ्यस्तानि सत्व प्रधानानि प्राधान्यात् खलु चित्तम तत्वे प्रणिधित्वसति तत्वस्य तमसात् हि तत्वात् अणिमादिकम् ऐश्वर्यमेव तत्त्वम् अभिमन्यमान तत्प्रणिधत्सति प्रणिधत्तेज सत्व प्राधान्यात् खलु चित्तम चित्ते यदा सत्वस्य प्राधान्यमस्ति अथ च तत्वे वास्तविके तत्वे प्रणिहितमनाय चित्तं ददन्नपि कुर्वन्नपि तत्वस्य तमसापि हि तत्त्वा तमोवृत्तेः उदरेकात् तत्त्वं यत्र पिहितम् आवृतमस्ति आवृतत्वात् और सत्वस्य च प्राधान्यमस्ति रजस्तमसो अत्र साम्यं नास्ति केवलं तमसा आवृतमस्ति सत्वस्य च प्राधान्यं रजसः तमोभिवर्धने अत्र सामर्थ्यं नास्ति रजो गुणः सर्वथा स्वल्पतरः तामसी वृत्तिरस्ति सत्वस्य प्राधान्यमस्ति ईदृश अवस्थायाम् अणिमादिकम् ऐश्वर्यमेव तत्त्वम् अभिमन्यमाना स्वीकुर्वाणा तत्प्रणिधत्सति प्रणिधत्ते च क्षणं किंचित् काल पर्यन्तं तमेव चिन्तयति लभते तु न तमसः आधिक्य परन्तु तदेव कामयते तदैव तत्रैव प्रवर्तते प्रणिधमनाद अथ रजसा क्षिप्यमानं तत्रापि अलब्ध स्थिति विशेषात् तत्प्रिय मात्र भवति अथ रजसा यदा क्षिप्तो भवति तत्रापि अलब्ध स्थिति विशेषात् तमसः मात्रा न दीयते अत्र च अलब्ध स्थिति रजो गुण प्रवर्तक एव भवति तमो गुण अवरोधक एव स्थितिरहितं भवति तो अलब्ध स्थिति विशेषात् तत् प्रिय मात्रं भवति शब्दादि प्रियता एव भवति भोग क्षमता न जायते इत्यादि अवस्थाया शब्दादिषु पुनः अस्य सरसवाही प्रेमान्निरूढ एव शब्दादिषु पुनः अस्य सरसवाही स्वाभाविका स्वाभाविका प्रीति प्रेमा प्रीति निरूढ़ एव स्थित एव अवरुद्ध एव निरोध सैव निरूढ़ अवरुद्ध एव भवति ततः पुरुषश्चेतयतः इत्युच्यते चेतयतः पुरुषश्चेतयतः इत्युच्यते न विषयाकारा बुद्धिम अनारूढ़ाया स्थिति शक्ति कथम विषय
अरे हर दिन का नहीं स्थिति विशेषण बहुत शब्दादि पुनः अस्य ये न प्रेम निरूढ़ तदनेन विक्षिप्तम चित्तम उत्तम विक्षिप्ते चित्ते सत्व प्राधान्यम यदा तदा क्षिप्तावस्थायां रजस तमसो साम्यम सत्वस्य च प्राधान्य तत्र ऐश्वर्यम शब्दादयः तस्य प्रियो भवति इति क्षिप्तावस्था संजाता अथ च मूढ़ावस्थायां अलब्ध स्थितिकः सन् तत्र तमसः आधिक्येन रजसः स्थापत्येन तत्र किमपि कामयति किमपि तस्य भोगादयः न भवन्ति स्थितिशीलो भवति अथ च विक्षिप्तावस्थायां तृतीय अवस्था विद्यते क्षिप्तावस्थायां तु प्रथमम् उक्तम् अणिमादि ऐश्वर्य शब्दादि विषयाः तस्य प्रिया भवन्ति शब्द विषय प्रियो भवति अणिमादि ऐश्वर्य प्रियो भवति क्षिप्तावस्थायां वही गुण परिणाम विशेषात् अवस्था भेदा इदानीं प्रतिपादय क्षिप्तावस्थायां रजस्तमसोः साम्यं सत्वस्य प्राधान्यम् द्वितीयायां मूढ़ावस्थायां तमसः बाहुल्यं सत्वस्य च स्वल्पस्य रजसस्य विशेषतः प्रवर्तकता नास्ति तस्याम् अवस्थायां स्थितिरेव भविष्यति किमपि कामयते केवलं किमपि भोगादि समर्थो न भवति मूढ़मेव अकर्तुं युक्तो भवति ईदृशी अवस्था याम तत्रापि पूजका तत्व प्राधान्यात् खलु चित्तं प्रणिधत्तति तत्वस्य तमसापि हि तत्त्वं सत्तत्वस्य अनुभवः ज्ञानादिकं सद्विषयकं न जायते सत्वस्य प्रद्योतनं प्रकाशनमपि तस्याम् अवस्थायां न जायते तमसः प्राधान्ये सत्त्वस्याधिकं भवति सत्त्वस्याधिकं सत्त्वे सति तत्र रजोगुण अपेक्षा प्रथममुत्तमं सत्त्वस्य प्रधानत्वं सत्त्वस्य प्रधानत्वं रजस्तमसोश्च साम्यम् अवस्थायां क्षिप्तावस्था तत्र ऐश्वर्यादिकं कामयते इदानीं सत्त्वमस्ति प्रधानत्वेन नास्ति सत्त्व प्राधान्य है ना क्षिप्तं तत्वे सत्त्व प्राधान्यात् खलु चित्तं सत्त्वे प्रणिधितदत् तत्वस्य तमसापि ततरा अणिमादिकम् ऐश्वर्यमेव तत्त्वम् अभिमन्यमान तत्प्रणिधत्त स्थितिर्युञ्जते शक्नोदय यत् सत्वस्य तु प्राधान्यं विद्यते सत्वस्य प्राधान्ये वस्तूनां प्रकाशनं भवति प्रकाशः संजायते किमपि अवरुद्धं न भवति सत्वस्य स्वभावः तमसश्च स्वभावः अवरोधकः अत्र ऊनत्वं नोक्तम् ऊने तत्र उक्तम् रजस्तमसो साम्यम् अत्र तमसः आधिक्यमस्ति प्राधान्यमस्तु सत्वस्य आधिक्यं तदपेक्षया तमसः न्यूनत्वम् अत्र न प्रतिपादितम् सत्वस्य प्राधान्येन प्राधान्यमुक्तम् प्रधानं सत्वगुणं तत्र विद्यते प्रधान रूपेण परंतु सत्वं कदा प्रकाशकं भवितुमर्हति यदि वस्तु स्वच्छंदं वस्तु अजता तो वस्तु पिहितं विद्यते प्रकाशेन तदेव वस्तु प्रकाशयितुं शक्यते यत् केनापि आवरणेन आच्छादितं न भवति कस्मिन् पुटकमध्ये वस्तु स्थापितमस्ति प्रकाशस्तु अस्ति किन्तु तत् साक्षात्कार कर्तुं शक्यते सत्वमस्ति प्रकाशः विद्यते परन्तु प्रकाशस्य वस्तुना साकं सम्बन्धे बाधकीभूतस्य
पुटकस्य विद्यमानते पुटक मध्ये स्थितस्य वस्तुना प्रकाशनं कर्तुं शक्यते यदि अवरोधता विद्यते तर्हि वस्तुना वस्तुसत्त्वस्य प्रकाशकं सत्त्वम् अस्ति परंतु तमसा पिहितत्वात् आच्छादितत्वात् तत्स्वरूपं सुस्पष्टं न भवति सत्त्वं च अनिमादिकम् ऐश्वर्यमेव कामयते कामना विद्यते परंतु तेषां वस्तु स्थिति प्रकाशयितुं न शक्यते अपंक्ते सुस्पष्टतया मुझे भवति सत्त्व प्राधान्यात् खलु चित्तं तत्त्वे प्रणिधित्वमपि तत्त्वस्य प्रणिधानं करोतु तत्कारणं सत्त्वस्य प्राधान्यं सत्त्वगुणः सत्तत्व प्रतिपादने एव प्रवर्तते सत्तत्व स्थापने एव प्रवर्तते तो तत्त्वे सतस्तत्वे वास्तविकत्वे याथार्थे प्रणिधित्वमपि प्रणीत चित्तोऽपि सन् सत्त्वस्य तत्त्वस्य तत्त्वं तावत् कीदृशं तमसा पिहितत्वात् अणिमादिकम् ऐश्वर्यमेव तत्त्वम् अभिमन्यमानं तत्त्वं तु अणिमादि ऐश्वर्यतः विलक्षणम् परंतु तत्वस्वरूपं पुरुषस्य वास्तविकं चैतन्य स्वरूपं प्रकृतेश्च निकृष्टं तदपेक्षया स्वरूपं बुद्धेः एतत् सर्वं पिहितमस्ति अतः तत्त्वं तेषां वास्तविकं स्वरूपं प्रतिपादयितुं तदानीम् अक्षमः तथा अनिमादिकं यत् ऐश्वर्यं तदेव वास्तविकं तदेव तत्त्वम् इति भ्रान्तः भवति न तत्त्वं नास्ति तस्यैव तत्त्वम् अभिमन्यमानः तत्प्रणिधत्ते प्रणिधत्ते चक्षम तस्याम् अवस्थायां तस्यैव चिन्तनं करोति तदेव तत्त्वं वास्तविकं तु नास्ति यत् तत्त्वम् अस्ति तत्तु तमसा पिहितम् यत् तत्त्वं नास्ति तत्र तत्त्वेन बोधः जायते मिथ्या ज्ञान रूपमेव तद्भवति एतादृशी इयम् अवस्था मूढ़ावस्था तमसा पिहितमस्ति तत्र क्षिप्तावस्था अस्ति यतो हि रजस् तमसोः समानत्वात् सत्त्वस्य प्राधान्यं सुस्पष्टं अथ रजसा क्षिप्यमानं प्रवर्तमानं क्षिप्यमानं प्रवृत्ति स्वभावः रजः प्रवर्तमानं तत्रापि अलब्ध स्थिति विशेषा तत्प्रियमात्रं भवति तत्रापि अलब्ध स्थिति विशेषा स्थिति स्थैर्यं तत्र नास्ति विक्षिप्तावस्था तृतीय अवस्था विद्यते अलब्ध स्थिति विशेषा प्रियमात्रं भवति वस्तुतत्वं परिज्ञातं न भवति शब्दादिषु पुनरस्य स्वरसवाही है ना प्रेमा निरूढ़ शब्द ये है इसको जो है प्रियमात्रम भवति क्या शब्दादिषु वही पंचतन मात्रादिषु सूक्ष्म भूतेषु शब्दादिषु पुनरस्य स्वरसत्वमा निरूढ़ ये शब्दादे यह वास्तविक स्वरूप तद वास्तविक स्वरूप तत्र तिरोहित अवस्तु तत्तदेव तत्र भासते वस्तुतः यादृशं पुरुषस्य स्वरूपं यादृशं च चित्तं तत्र तन्न भासते अवस्थाया न भासते तत् अनेन विक्षिप्तं चित्तम् उक्तम् अतः चित्तं विक्षिप्तं तत्र वास्तविक स्वरूपस्य परिज्ञानं न हि चित्तस्य न वा पुरुषस्य तिसृषु अवस्थासु एतेषां स्वरूप निश्चयो न इत्थं भवति क्षिप्तं चित्तं दर्शयन् मूढ़मपि सूचयति तदेव उसी व्याख्या क्षिप्तं चित्तं ये उसको भाष्य
द्योतमान तदेव अनित्यम् अधर्माज्ञान वैराग्य रूपो भवति इति सूचित तदेव यदा हि तमो रजः विजित्य प्रसिद्धम् यदा रजसः रजसस् ये रजो ही यदा ही तमो रजः विजित्य प्रसिद्धम् तदा चित्त सत्वावरक तमः समुत्तारणे असक्तत्वा रजसः तमस्थगितं चित्त धर्मादि उपगच्छति। यस्मिन् काले तमो गुण रजः विजित्य द्वितीयांतं द्वितीयं गृहीतम् प्रथमांतं यदा तमो रजः विजित्य विजित्य अर्थ अभिभूय अभिभूय प्रसिद्धं विकसितं विद्यते उन्मुखीकृतम् अस्ति तमसः विस्तारः अस्ति तदा चित्तसत्त्वावरकतमः समुत्तारणे असक्तत्वः चित्तसत्त्वस्य आवरकं तमः असा समुत्सारितो विद्यते प्रसिद्धः विद्यते तस्य प्रसारणेन प्रसारणे दूरीकरणे समुत्सारणम् अत्र दूरीकरणं चित्तसत्त्वावरकस्य तमसः दूरीकरणे असक्तत्वात् रजसः तमः स्थगितं चित्तधर्मादि उपगच्छति। रजसः समुत्सारणे असक्तत्वात् तमसा स्थगितं तमसा धर्म ज्ञान वैराग्यैश्वर्यादिकं यत् स्थगितं विद्यते चित्त धर्मादि तत उपगच्छति। अधर्मादिकम् अधर्माज्ञान वैराग्य नैश्वर्यादिकम् उपगच्छति। ज्ञानञ्च विपर्यय ज्ञान ज्ञानम् अभाव प्रत्यालंबनं च निद्रा ज्ञानमुक्तम्। अत्र यत् धर्माधर्म ज्ञानाज्ञानम् इत्यत्र अज्ञानं विपर्यय ज्ञानं ज्ञानम् अभाव प्रत्यय विषयकम् यत्र किम कश्चन भावः न प्रतीयते अभाव विषय लंबनी वृत्ति निद्रा वृत्ति यथा भवति निद्रा ज्ञानमेव अज्ञान पदवाच्य अज्ञानं च विपर्यय ज्ञानम् अज्ञानं विपर्यय ज्ञानम् अभाव प्रत्यय विषयकं च निद्रा ज्ञानवदेव बोध्यम्। यथा निद्रा वृत्ति अर्थात सुषुप्तौ किमपि न भासते सुषुप्ति वेला एवमेव यदा तमसा सर्वं प्रहितमस्ति पिहितमस्ति तदापि निद्रा वृत्तिवत् अज्ञानमेव तत्र जायते अज्ञानस्यापि उद्रेकः। अज्ञानञ्च विपर्यय ज्ञानम् एकं विपर्यय ज्ञानं जातं तच्च अभाव प्रत्ययालंबनं च निद्रा ज्ञानं वेदसूत्रत्व अज्ञान भी विपर्यय ज्ञानम् अज्ञानस्य विपर्यय ज्ञानं तत्र अज्ञानं ज्ञानस्य अभाव अभाव अज्ञानस्य अज्ञानमवलम्बते अर्थात ज्ञानस्य अभावः तत्र भवति ज्ञानेन विपरीतम् विपर्यय पदेन भ्रांत्यात्मकं भ्रमात्मकं ज्ञानं न ग्राह्यम् विपर्ययो मिथ्या ज्ञान शब्देन यदुक्तं तत्र शब्दार्थः अत्यजेत अज्ञानं तावत् ज्ञानाभावः ये उच्यते अभाव प्रत्ययञ्च निद्रा वृत्तौ अवलम्बते निद्रा
अभाव प्रत्यय विषयकं ज्ञानम निद्रावृत्तारेव भवति। हाँ हाँ अभाव प्रत्यानंद निद्रा वृत्ति विद्यते न सुषुप्ति तत्र ज्ञानं भवति। अज्ञानं तावत् पृथक् पृथक् प्रतिपादितम्। अज्ञानं किं विपर्यय विपर्यय विषयिणी वृत्तिष्ठा निद्रा वृत्ति एक एव भवति। एक एव अन्यत् किं प्रतिपाद्यते? अभाव प्रत्यय अन्यदवस्था यही पाठ है। पाठ में देखिए तदेव सुस्पष्ट अज्ञानमेव सुस्पष्ट। हाँ यदि पौर्वापर्येणापि भावः विज्ञायते ग्रंथस्य पौर्वापर्येण अत्र अज्ञानं तामसवृत्त्या भवति। पिहितं भवति ज्ञातं न भवति। चर्चा अज्ञानस्य विद्यते तच्च अज्ञान वृत्ति कीदृशी तो विपर्ययात्मिका वृत्ति अज्ञानम अविद्या नहीं प्रमाण विपर्यय विकल्प निद्रा स्मृतय पंचवृत्तय सन्ति नव तत्र वृत्तिषु मध्ये अज्ञानात्मिका का वृत्ति अरे धनंजय मध्ये न किंचित वक्तव्यम। प्रश्नकर्ता पृच्छति उत्तरदाता विद्यते नहीं अहम मन्ये मध्य क्वश्चन अन्य प्रतिभागी उत्तरं दद्यात् तर्हि अस्याः व्यवस्थायाः लोकसभा तक किंचित वैलक्षण्य है न। अत्र श्रोतव्यं श्रुतवा यदि काचन शंका ईदृशी स्यात् तत्र अपेक्षा विद्यते साहाय्यस्य तदा वक्तव्यं मध्ये तु व्यवधानं जातं है न। इदानीम् अज्ञानं भव तमसा उच्यते सत्त्वगुणसत्त्वेपि यद्यपि सत्त्वं गुण प्रकाशक तेन प्रकाशो जायते समस्त वस्तूनां स्वरूपस्य वास्तविकस्य परिज्ञानं भवति। सत्त्ववृत्ति सत्त्वं गुणः अत्र विद्यते परन्तु तमसात् ही तत्त्वात् इदानीं पूर्वं प्रतिपादितं तमसात् ही तत्त्वात् तत्र अज्ञानमेव भवति। तो अज्ञानात्मिका का वृत्ति जिज्ञासा तत्र जायते। अज्ञान रूपा तो काचन वृत्ति न प्रतिपादिता प्रमाण विपर्यय विकल्प निद्रा स्मृतया पंचवृत्तय प्रतिपादिता सन्ति। तो अज्ञानं च विपर्ययः तर्हि विपर्ययात्मिका कीदृशी वृत्ति तत्र यदि जिज्ञासा यदि उत्थाप्यते चकारद्वयस्याभिसार्थक्यम् अज्ञानं च पीतपदात् अज्ञान अज्ञानात्मिका का वृत्ति तत्र संजाता तो विपर्ययात्मिका अज्ञानं च श्रूयता प्रथम श्रूयता अज्ञानं च विपर्यय विपर्ययस्य कीदृशः अत्र विपर्ययस्य भिन्न भिन्न स्वरूपता भवति। अत्र कीदृशः विपर्ययः अत्र तामसवृत्त्यवस्थायां तामसस्वभावः स्थित्यात्मकः निरोध निरोध अभिप्रतिपादिता सर्वेषां वस्तूनां निरोध स्थितिर्जायते किमपि इतस्ततः न भवति। रजसः विलुप्तत्वात् प्रवर्तकस्य रजसः अविद्यमानत्वात् प्रवर्तते न स्थितिमात्रं जायते स्थितिरेव मिति। तो कीदृशी स्थिति अभाव प्रत्ययस्यापि बोधः स्थितिरपि इति कथं तो निद्रावृत्तिवत् दृष्टान्तः। तदनन्तरं तत्र शङ्का जायते अज्ञानवृत्ति विपर्ययवृत्ति निद्रावृत्ति को वेदः तत्प्रतिपादनार्थम् आयुर्वेदः
निद्रा वृत्त्या अभाव प्रत्याहार प्राप्तता वेद प्रतिपादित हाँ अभाव प्रत्यय लंबन साधुत्व निद्रा वृत्ति अपरिक्ता विद्यते है ना। तो अपरिक्ता वृत्ति विद्यते विपर्यय वृत्तयो अस्यापि यदि अवरुद्धात्मिका तर्हि ईदृशी ये संख्या सत्य ईदृशी यदि शंका उपस्थिता स्यात् निद्रा वृत्ति प्रमाण विपर्यय विकल्प निद्रा स्मृते निद्रा वृत्तिरपि अतिरिक्ता विद्यते है ना। तर्हि अत्र हि निरोधा विषयावरोधा तत्तु निद्रा स्वरूप एव विपर्यय स्वरूप स्वरूप। तो अत्र वृत्ति जाता स विपर्यय। तो अत्र विपर्यय वृत्ति एतदपि तथैव अवरोध रूप एव निरोध रूप एव निरोधश्च तावत् अभावात्मक एव तत्र अभावत्वेन अभाव प्रत्ययम् अवलम्बते निद्रावृत्तम् अभाव प्रत्ययम् अवलम्बते अत्र तावत् निरोधात्मकत्वम् अवलम्बते। अतः विपर्यय विकल्प निद्रा भेदेन एव अर्थः कर्तुं शक्यते। संगति क्या संगत एव ऐसा निद्रा तो मया ध्यान निद्रा भी पृथक वृत्ति विपर्ययोपि प्रमाण विपर्यय विकल्प निद्रा निद्रा वृत्तित्वे नाम ततश्च मूढ़ावस्था सूचिता भवति एतत् प्रदर्शनेनैव एतस्य प्रदर्शनेनैव मूढ़ावस्था तत् प्रदर्शिता भवति तत्रापि अन्यासां वृत्तीनां राजसवृत्तीनां सात्विकवृत्तीनां निरोधः जायते अतः मूढ़ावस्था अनैश्वर्यं सर्वत्र इच्छा प्रतिघात ऐश्वर्यम इच्छाया अप्रतिहता गति इच्छाया अप्रतिघाता ऐश्वर्य और प्रतिघाता इच्छाया अनैश्वर्य अनैश्वर्यम सर्वत्र इच्छा प्रतिघाता अधर्मादि व्याप्तम चित्तम भवति इत्यर्थः। अधर्मे अज्ञाने च जाते अनैश्वर्यम भवति अधर्म अज्ञान एतदनन्तरमेव अनैश्वर्यम् धर्मेण ज्ञानेन ऐश्वर्य धर्म ज्ञान वैराग्य तदनन्तरम् ऐश्वर्य अनैश्वर्यं तावत् अधर्म वृद्धौ अज्ञान वृद्धौ एव सर्वत्र इच्छाया प्रतिघाता जायते चित्तं भवति अधर्मादिव्याप्तं चित्तं भवति यदा तु तदैव चित्तसत्त्वं तदेव चित्तसत्त्वम् आविर्भूत सत्त्वम् अपगततमः पटलं सरजस्कं भवति तथा धर्म ज्ञान वैराग्य ऐश्वर्यान् अभ्युपगच्छति। चतुर्थी यमोस्ता यदा तदेव चित्तसत्त्वम् आविर्भूत सत्त्वम् सत्त्वस्य आविर्भूतः अत्र जातः तत्र सत्त्वस्य प्राधान्यमुक्तमासीत् तत्र द्वितीय अत्र सत्त्वम् आविर्भूतं सत्त्वम् अपगत तमः पटलं तामसी वृत्ते अभिभवः संजातः एतादृशवस्था स्वरजोगुणस्य च वृत्ति प्रचलिता विद्यते तदा धर्म ज्ञान वैराग्य ऐश्वर्याणि अभ्युपगच्छति अतः प्रक्षीणेत व्यक्ति खुशी नियत